नवग्रहे कवचम्। नवग्रहे कवच का पाठ प्रत्येक दिन श्रद्धा पूर्वक करने से व्यक्ति के जीवन से रोग, कष्ट, ग्रहों के दोष, शत्रु बाधा, अनिष्ट नजर, अशुभ प्रभाव और अमंगलकारी आदि से मुक्ति मिलती है। नवग्रह कवच से व्यक्ति के जीवन में खुशहाली, धन संपत्ति, वैभव और यश की प्राप्ति होती है। ओम शिरो मे पातु मारतण्डः कपालं रोहणीपतिः मुखं अङ्गारकः पातु कण्ठं च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनैः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराह सर्वाङ्गमेव च तिथयो अष्टौ दिशः पातु नक्षत्राणि वपः सदा अंसौ राशः सदा पातु योगश्च स्थैर्यमेव च सुचिरायः सुखी पुत्री युद्धे च विजयी भवेत् रोगात् प्रमुच्यते रोगी बन्धो मुच्येत् बन्धनात् श्रियं च लभते नित्यं हृष्टिस्तस्य न जायते यः करे धारयेन नित्यं तस्य हृष्टिर्न जायते। पठनात् कवचस्यास्य सर्वपाप प्रमुच्यते मृतवत्सा या च नारी काकबन्ध्या च या भवेत् जीववत्सा पुत्रवती भवत्येव न संशयः। एतां रक्षां पठेद्यस्तु अङ्गं स्पृष्ट्वापि वा भवेत्। इति नवग्रहे कवचम्।